Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare Hare. एतानि पुष्पाणि ओम भूर्भुवः स्वः शांति तत्साधिष्ठित गणेशादि देवता। हरे राम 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 Hare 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 Krishna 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 Hare Hare. देवता यो नमः। पुनर्मालाय इदं पुष्पमाल्यम् ओम भूर्भुवः स्वः शांति तत्साधिष्ठित गणेशादि गणेशादि देवता यो नमः। हे Hare Ram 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 Hare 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 Krishna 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 Hare Hare. देवता यो नमः।